मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे उगितश्च इति सूत्रस्य अर्थः दृष्टः। उगिदन्तात् प्रातिपदिकात् स्त्रियां ङीप् स्यात् इति। ततः भवति पचन्ति इति रूपद्वयं साधितं। तत्र पचन्ति इत्यत्र शप्ष्यनोर्नित्यमित्यनेन सूत्रेण नुमागमः भवति इति स्मारितं। किञ्च गोमच्छब्दनिरूपणावसरे विशिष्टः सिद्धान्तः तत्र उगिदचाम् इति सूत्रमादाय यः अस्माभिः ज्ञातः तस्यापि स्मारणं कृतं, तस्य प्रयोजनञ्च अत्र उक्तं। तत्र उक्तम् उगिदचाम् इति सूत्रे अजग्रहणेन धातोः चेत् उगित्कार्यं तर्हि अञ्चतेः एव इति नियम्यते। तेनेह न उखास्रत् इति। उखास्रत् इत्यत्र उदित् वर्तते धातुः चेदपि तत्र उगिदन्तत्वात् ङीप् न भवति। क्विपि सति उखा इति उपपदपूर्वकत्वे स्रस् इति धातोः क्विप् भवति। अनिदिताम् इत्यनेन न लोपः भवति। एवम् उखास्रत् नाम तत्र सकारस्य वसुस्रंसु इत्यादिना दत्त्वे सति उखास्रद् विकल्पेन चर्त्वे सति उखास्रद् इति रूपद्वयं भवति। एवमेव पर्णध्वस् इति शब्दात् पर्णध्वद् इति भवति। अत्रापि ङीप् न भवति। अन्यथा उखास्रसि पर्णध्वसि इत्यादीनि अनिष्टानि रूपाणि भवन्ति स्म। तानि तु नापेक्षितानि इति पठितं। ततः तत्र उक्तम् अञ्चतेस्तु स्यादेव, नाम अञ्चधातोः तु उगित्कार्यं भवत्येव। अतः तत्र तु तदेव न लोपादिकम् इति विधाय प्राची प्रतीचि इति रूपद्वयं भवत्येव, यच्च अस्माभिः हलन्ताधिकारे अपि साधितं। ततः तत्र वनोरच इति सूत्रं पठितं। तत्र वन्नन्तात् तदन्तात् च प्रातिपदिकात् स्त्रियां ङीप् स्यात् इति अर्थः दृष्टः। रश्चान्तादेशः इति। अतः तत्र उक्तं यत् वन्निति क्वनिप् मनिपां सामान्यग्रहणं, वन् इत्यनेन एते प्रत्ययाः गृह्यन्ते इति। ततः परिभाषा पठिता। नाम वन्नन्तात् इति अर्थः तु ज्ञायते तदन्तविधिना, परन्तु वन्नन्तान्तात् इति अर्थः कुतः लभ्यते इति चेत् तदर्थं परिभाषा काचित् पठिता। प्रत्ययग्रहणे यस्मात् सः विहितः तदादेस्तदन्तस्य ग्रहणम् इति। नाम तदन्तस्यापि ग्रहणं भवति, तदादेरपि ग्रहणं भवति इति तत्र उक्तम्। तेन प्रातिपदिकविशेषणात् तदन्तान्तमपि अत्र लभ्यते इति उक्तम्। तेन सुत्वानम् अतिक्रान्ताः इत्यत्र सुत्वन् नाम अतिसुत्वन् नाम वन्नन्तान्तम् इदं पदं भवति, नाम वन्नन्तं यस्य अन्ते। अतः अत्रापि ङीप् अपि च नकारस्य रेफः च विहितः अतिसुत्वरी इति रूपं साधितम्। एवमेव शर्वरी शर्वन् इति शब्दात् नैव, ततः पूर्वम् अतिधीवरी इति साधितम्। केवलात् वन्नन्तात् तु उदाहरणं शर्वरी इति दृष्टम् अस्माभिः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः पठिताः। सुत्वरी धीवरी शर्वरी इति वन्नन्तस्य नैव किञ्चित् इतः अपि पूर्वतः पठामि। शर्वरीति इति पश्यन्तु।
श्रूहिंसायाम् आदौ वनिपश्च अन्येभ्यो विदृश्यते इति भाषायामपि वनिपु सार्वधातुकार्धधातुकयोः इति गुणः वनोरज इति ङीप्रश्च वन्नन्तस्योदाहरणमेतत् अतिशर्वरी इति पाठे तु इदमपि वन्नन्तस्योदाहरणं सुत्वरी धीवरी शर्वरी इति वन्नन्तस्योदाहरणानि इतः पूर्वं किं वन्नन्तस्येति न वन्नन्तान्तस्योदाहरणं तदनन्तरमुक्तं सुत्वरी धीवरी शर्वरी इति वन्नन्तस्योदाहरणानि इति नाम पाठभेदः दृश्यते क्वचित् शर्वरी इति न मूले अतिशर्वरी इत्येव दृश्यते परन्तु अतिशर्वरी इति यदि अस्ति तर्हि वन्नन्तस्यापि उदाहरणानि अत्र ज्ञेयानि तानि च सुत्वरी धीवरी शर्वरी इत्यादीनि भवन्ति इति व्याख्यात्र पृथक्तया वन्नन्तस्यापि उदाहरणानि अत्र परिगणितानि सम्यक् ततः अग्रे वार्तिकम् एकम् अस्माभिः आरब्धं वनो न हरिति वक्तव्यम् इति पूर्ववत् वन्नन्तं वन्नन्तान्तं च गृह्यते नाम अत्रापि हष इति पञ्चमी इत्युक्तं वन अपि पञ्चमी एव अत्र गृह्यते तद् वार्तिकस्य अर्थं पठित्वा अस्माकं स्पष्टता भविष्यति एतावान् विषयः अस्माभिः गते पाठे तत्र पठितः अयञ्च पञ्चमः पाठः स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे सम्पन्नः अधुना तावत् षष्ठः पाठः स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे अग्रे आरब्धो भवति सम्यक् तर्हि अस्य वार्तिकस्य अर्थः इदानीम् अग्रे द्रष्टव्यः वर्तते मूले अर्थः स्वयम् अपि ग्रन्थकारेण वक्ष्यते मूलकारेण वक्ष्यते परन्तु तावत्पर्यन्तं व्याख्याता किं कथयति इति पश्यामः कथयति तेन इत्यतः पूर्वं किमुक्तं पूर्ववद् वन्नन्तं वन्नन्तान्तं च गृह्यते हष इति पञ्चमी तेन इत्यतः पठनीयमस्ति तेन च धातोः इति अधिकृत्य विहितेन वना आक्षिप्तं धातोः इत्येतद् विशेष्यते तदन्तविधिः इति ङीपिति ङीपिति रश्चेति च अनुवर्तते नाम ङीप् इत्यपि अनुवर्तते रः इत्यपि अनुवर्तते इति भावः तेन च अर्थात् धातोः इत्यधिकृत्य विहितेन वना नाम धातोः इति अधिकारं विधाय यः वन् विहितः धातोः सह वन् विहितः अर्थात् तेन धातोः आक्षेपात् अर्थः लभ्यते इति भावः अतः धातोः इत्यनेन विशेष्यते अतः विशेष्यविशेषणे लब्धे तदन्तविधिः अत्र उपलब्धो भवति इति भावः सम्यक् अग्रे कथयति तदाह हसन्तादिति मूले सूत्रार्थः अवलोकनीयः हसन्ताद्धातोः विहितः यः वन् तादृशः धातुः अपेक्षितः यस्य धातोः अन्ते हश् प्रत्याहारस्य वर्णः भवति हसन्ताद्धातोः विहितः यः वन् तदन्तात् तदन्तान्ताच्च नाम हसन्ताद्धातोः विहितः यः वन् तदन्तात् हसन्ताद्धातोः विहितः यः वन् तत् अन्ते अस्ति यस्य नाम हसन्तः वन् वन्नन्तः हस् धातुः अन्ते अस्ति यस्य तादृशान्तादपि प्रातिपदिकात् ङीप् रश्च न इत्यर्थः नाम ङीप् प्रत्ययः रश्च र इति च न भवति इति उच्यते सम्यक् अयं निषेधः अस्ति सर्वत्र ङीप्रत्वे प्राप्ते परन्तु
एतेन तु तत्र निषेधः उच्यते। तदर्थम् अवधानमिदमेव कर्तव्यं। वन् यस्मात् धातोः विहितः सः धातुः हश् प्रत्याहारान्तः न स्यात् इति कथयति। विहितविशेषणस्य प्रयोजनं दर्शयन् वन्नन्तोदाहरणं दर्शयितुमाह इति। हषन्तात् धातोः विहितः यः वन्, एवं रीत्या विहितविशेषणत्वम् आश्रितं खलु। नाम हषन्तात् धातोरेव विहितः स्यात् सः वन्। एतादृशं विहितविशेषणत्वं यत् स्वीकृतं तस्य प्रयोजनम् इदानीम् अग्रे दर्श्यते। वन्नन्तस्य उदाहरणं दर्श्यते। ओण्ड्र इत्यादिना मूले पश्यन्तु। ओण्ड्र अपनयने इति अस्ति धातुः, एवं किल। अत्र ऋदित् अयं धातुः भवति, ऋकारस्य इति संज्ञा भवति, ऋवर्णस्य इति संज्ञा भवति, लोपः भवति, ओण् इति अवशिष्यते, एवं खलु। अत्र अयं धातुः हषन्तः अस्ति वा इति चेत् अस्ति। हयवरट लण ञमगणनं झभञ्घाढ दश घाढ धष जबकड दश, एवं खलु। अतः ण वर्णः हश् प्रत्याहारे अन्तर्भवत्येव। अतः हषन्तः एषः धातुः अस्ति। सम्यक् कथयति। वनिप् मूले उक्तं खलु। वनिप् इति केन कथयति व्याख्याता। अन्येभ्योपदृश्यते इत्यनेन इति शेषः। सम्यक्। एतेन वार्तिकेन एतेन सूत्रेण भवति इति। अतः ओण् वन् इति भवति। अग्रे तत्र कथयति, व्याख्याता तु कथयति अवा, परन्तु तत्र मूले एकं सूत्रं प्रदत्तं वर्तते। विड्वनोरनुनासिकस्य, एवं खलु सूत्रं। तस्य अर्थः ईषदत्र भवति द्रष्टव्यः। विड्वनोरनुनासिकस्यात्, अनुनासिकस्य अत् इति कः अर्थः इति चेत्, विटि वनि च प्रत्यये परतः, नाम विट् प्रत्ययः परतः भवति अथवा वन् प्रत्ययो वा परतः भवति, तदा अनुनासिकान्तस्य अङ्गस्य आकारः इति आदेशः भवति। सम्यक्। तदेव व्याख्याता अग्रे इदं कथयन् अस्ति। ओण् इत्यस्मात् वनिपि का स्थितिः जायते। ओण् वन्। विड्वनोरनुनासिकस्यात् इति णकारस्य आत्वे का स्थितिः जाता। ओ आ वन्, एवं खलु। णकारस्य अत्वेन आत्वे आत्वं विधीयते। ओ आ वन्। सम्यक्। ओकारस्य अवादेशे अव आ वन्, अवावन् शब्दः, एवं खलु। कथयति स्त्रीत्वस्फोरणाय ब्राह्मणी इति विशेष्यं। मूले उदाहरणं दत्तं खलु। अवावा ब्राह्मणी इति इत्यस्ति। तर्हि तत्र अवावन् इति शब्दः सिद्धः। अतः अत्र तदेव सुप्रत्ययः आयाति, हल्ङ्यादिन तस्य लोपः भवति, उपदः दीर्घः भवति। अवावानस् न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्यापि लोपः भवति। अवावा इति रूपं सिद्धं भवति। सम्यक्। व्याख्याता कथयति अत्र ओण् इति धातोः हषन्तात् वन् विहितः। सम्यक्। तदन्तत्वात् नङीब्रत्वे किन्तु राजवत् रूपं। सम्यक्। यतोहि वार्तिकं प्रवृत्तं खलु। किं वनो न हस् इति वक्तव्यम् इति। हषन्तात् धातोः वन् अत्र विहितः वर्तते, अतः ङीप्रत्ययम् इति उभयमपि न भवति। अन्यथा अवारी इति किमपि अनिष्टं रूपं भवति स्म, परन्तु रूपं तु अपेक्षितम्। अवावा। अतः अवावा अवावानौ अवावानः अवावा अवावानम् अवावानौ अवाव्नः राज्ञः इतिवत्। राज्ञा अवाव्ना अल्लोपो नः इति स्मर्तव्यं। सम्यक्। राज्ञे अवाव्ने राज्ञः अवाव्नः राज्ञः अवाव्नः। सप्तम्यां राज्ञी अवाव्नि
द्विवचने बहुवचने अपि रूपाणि अस्माभिः ऊहितुं शक्यान्येव, यतोहि समग्रं शब्दाधिकारप्रकरणं पठित्वा वयम् अत्र आगताः स्मः। समीचीनम्। अग्रे कथयति, हशन्तात् धातोः परः यः वन् इति व्याख्याने तु, नाम तत्र मूले विहितविशेषणत्वेन व्याख्यानं कृतं वर्तते। हशन्तात् धातोः यः वन् विहितः इति खलु उच्यते। यदि एवं सूत्रार्थः क्रियेत, कथं हशन्तात् धातोः परः यः वन्, एवं रीत्या यदि व्याख्यानं कुर्मः, तदा व्याख्याने तु कथयति आत्वे सति, नाम आत्वं भविष्यति। ओ आ वन्, वनः हशः परत्वाभावात्, नाम यः हश् वर्तते सः वनः परतः न लभ्यते। हशः परतः न लभ्यते यतोहि ण इत्यस्य स्थाने तु आत्वं जातं। केन? विड्वनोरनुनासिकस्यात् इत्यनेन। कथयति परत्वाभावात् निषेधो न स्यादिति भावः। अतः निषेधः न भवति तदा ङीप्रत्यये स्यातामेव, अनिष्टं रूपं स्यात्। अतः विहितविशेषणत्वम् आश्रितम्। अतः एवं रीत्या मूले अर्थः आश्रितः हशन्तात् धातोः विहितः यः वन् इत्येवं। सम्यक्। ततः अग्रे उक्तं वन्नन्तान्तम् उदाहरति। एतावता वन्नन्तात् ङीपरत्वयोः निषेधः उक्तः। अधुना वन्नन्तान्तात् ङीपरत्वयोः निषेधस्य उदाहरणं प्रस्तूयते। राजयुध्वेति मूले अस्ति खलु, राजयुध्वा कथयति, विग्रहं दर्शयति, राजानं योधितवती इति, एवं किल। कथयति भूते कर्मणि क्विब् इत्यनुवर्तमाने राजनियुधिक्रियः इति क्वनिप् इति इत्यस्ति। नाम तत्र भूतार्थे कर्मणि क्विप् इति प्रत्ययः अनुवर्तते। क्व राजनियुधिक्रियः इत्यत्र कस्तस्य अर्थः इति चेत् तदेव कथयन्नस्ति अग्रे। कर्मीभूते राजनि, कर्मोपपदरूपः यः राजन् इति शब्दः, तस्मिन् उपपदे युधेः, नाम राजन् इति उपपदपूर्वकत्वात् युधधातोः, क्रियश्च अपि च अपरः क्रीधातुः, कृ इति धातुः, अत्र युधधातुः स्वीकृतः वर्तते। क्वनिपि नाम नैव किं क्वनिब् इति तदर्थः, नाम क्वनिब् इति प्रत्ययो भवति इति तस्य अर्थः। कस्य अर्थः? राजनि युधिक्रियः इत्येतस्य अर्थः इति भावः। सम्यक्। आन्तरिका स्थितिः जायते। राजन् युध् क्वनिप् वन् अवशिष्यते। राजयुध् वन् कथयति उपपदसमासे सुब्लुकु, एवं खलु। उपपदसमासः भवति उपपदमतिङ् इत्यनेन सुब्लुक् भवति, नाम समासप्रक्रियायां येषां सुपां श्रवणं भवति तेषां लुक् भवति राजयुध्वन् शब्दः, एवं खलु। राजयुध्वन्, राजयुध्वन् इति शब्दः भवति। तर्हि इदं पश्यन्तु, अत्र वस्तुतः वन्नान्तं किं? युध्वन्। तदन्तान्तम् अपि किं? राजयुध्वन् इति कथयति। अत्र हशो विहितः वन्, नाम युद्ध इत्यत्र धकारः हश् प्रत्याहारे अन्तर्भवति खलु। अतः तस्मात् विहितः वन्। तदन्तो युध्वन् शब्दः, नाम वन्नन्तः कः शब्दः? युध्वन् इति शब्दः वर्तते। तदन्तः राजयुध्वन् शब्दः। अतः तदन्तः इति न, तदन्तान्तः शब्दः अत्र वन्नन्तत्वेन अस्ति चेदपि ङीपरत्वयोः निषेधो भवति। कथयति तदन्तो राजयुध्वन् शब्दः, अतो न ङीब्रादेशौ इत्यर्थः। अतः अत्र ङीप् इति प्रत्ययः ऋ इति च आदेशः अपि न भवति इति भावः।
अतः राजन् शब्दवत् रूपाणि भवन्ति अत्रापि राजयुध्वा राजयुध्वानो राजयुध्वानः एवं खलु राजयुध्वानं राजयुध्वानो राजयुध्वनः अल्लोपो नः इत्यपि तस्मिन् स्थले स्मर्तव्यम्। सम्यक्। ततः अग्रे कथयति बहुव्रीहौ इदं वार्तिकमस्ति। किमुच्यते एतेन वार्तिकेन? वनो रच इति विधिः बहुव्रीहौ वा स्यात् इत्यर्थः। अनो बहुव्रीहेः इति निषेधस्य अपवादः। अनो बहुव्रीहेः इति सूत्रम् अस्माभिः अचिरेण अग्रे पठिष्यते। अन्नन्ताद् बहुव्रीहेर्नङीप् इति वक्ष्यते अग्रे। परन्तु वनोरच इति यः विधिः सः बहुव्रीहौ विकल्पेन भवति इति एतेन वार्तिकेन उच्यते। केन? बहुव्रीहौ इत्यनेन। एवं खलु। अतः प्रकृते बहुधीवरी नाम तत्र उदाहरणद्वयं दत्तं खलु। बहुधीवरी बहुधीवा एवं खलु। अत्र बहुव्रीहिः वर्तते। कथं विग्रहः? व्याख्यात्रा विग्रहः उच्यमानः अस्ति। बहवः धीवानः यस्याः इति विग्रहः। बहुधीवेति ङीवृत्वयोः अभावे राजवद्रूपम् एवं खलु। नाम ङीवृत्वे यस्मिन् पक्षेन भवतः तत्र राजवद्रूपं। बहुधीवा बहुधीवानो बहुधीवानः। यत्र तु ङीवृत्वे भवति तत्र तु नदीशब्दवत् रूपाणि बहुधीवरी बहुधीवर्यौ बहुधीवर्यः इत्यादीनि च तत्र रूपाणि ज्ञेयानि। सम्यक्। ततः अग्रे बहवः धीवानः यस्याः इति विग्रहः। अस्तु एतदुक्तम्। अग्रे कश्चन विचारः। न च इत्यतः न च बहूनि पर्वाणि यस्याः सा बहुपर्वा इत्यत्रापि ङीप्रत्ययविकल्पः स्यादिति वाच्यम्। कुतः कथयति? अल्लोपो नः इति उपधालोपयोग्यस्थले एव एतद्वार्तिकस्य प्रवृत्तेः इति भाष्ये उक्तत्वात्। बहूनि पर्वाणि पर्वाणि एतद् सत्यम्। अल्लोपो नः इत्येतस्य कृते भत्वमपेक्षितं खलु। नपुंसकलिङ्गे भत्वं न लभ्यते इत्यस्ति भावः। अतः अल्लोपो नः इत्यत्र उपधायोग्यस्थले एव बहुव्रीहौ इति वाक्यस्य प्रवृत्तिः भवति। अतः बहुपर्वा इत्यत्र ङीपरत्वेन भवतः इति भावः। कथयति? बहुपर्वन् शब्दे च न संयोगाद्वमन्तात् इत्यल्लोपनिषेधात्। एवम् बहुपर्वन् शब्दे इत्यत्र मया यत् कारणमुक्तं पूर्वं तन्न। अत्र न संयोगाद्वमन्तात् इति पूर्वं पठितमस्ति खलु अस्माभिः। तेन अल्लोपस्य निषेधः उच्यते। अतः प्रकृते बहुव्रीहौ इति वार्तिकमपि न प्रवर्तते। सम्यक्। अतः बहुपर्वा बहुपर्वाणौ बहुपर्वाणः इत्येवमेव रूपाणि अत्र ज्ञेयानि। अन्यथा बहुपर्वरी इति किमपि अनिष्टं रूपं भवति स्म इति भावः। समीचीनम्। अग्रे कथयति पक्षे इति। किं कथयति? मूले पक्षे डाब् वक्ष्यते इति। ङीप्रत्वा भावपक्षे नाम बहुव्रीहौ इत्यनेन विकल्पः खलु उच्यमानः वर्तते। तत्र विकल्पः प्रायः भाष्यारम्भसामर्थ्यात् वा इति। तत्र अनो बहुव्रीहेः इत्यस्य निषेधस्य अपवादः अयम् उच्यते। बहुव्रीहौ इति वार्तिकम् अपवादः वर्तते। तर्हि कदाचित् अनो बहुव्रीहेः इति पश्चादागमिष्यति। द्वित्राणि सूत्राणि पठित्वा तत्सूत्रं वयं पठिष्यामः। प्रकृते विकल्पविधिः कुतः अनुवृत्तः अथवा विकल्पविधेः सम्बन्धः कथम् इति नोक्तवान् एषः। कदाचित् भाष्ये विकल्पः उक्तः स्यात् वा अथवा अत्र
पादोऽन्यतरस्यामिति अन्यतरस्यामिति अग्रे यदुक्तं तस्यैव कश्चन सम्बन्धः अणो बहुव्रीहेः इत्यत्रापि अस्ति वा इति द्रष्टव्यं। यतोहि मूले तु बहुव्रीहौ इति एतावदेव वार्तिकम् उच्यते, परन्तु पाठभेदेन बहुव्रीहौ वा इत्यपि दृश्यते। मम पुरतः अन्येपि द्वित्राः पाठाः सर्वदा भवन्ति। तत्र वयम् अस्य पाठं बहुव्रीहौ वा सत्यं वा इत्यपि दृश्यते स्थलान्तरे। अतः अत्र वा इति योजयामः, तेन भ्रान्तिरेव न भवति, स्पष्टता जायते। समीचीनं भवतु। ततः अग्रे उच्यते। किमुक्तं? पक्षे डाब् वक्ष्यते। केन? व्याख्याता कथयति ङीवृत्वाभावे डाबुभाभ्याम् अन्यतरस्यामिति डाप् वक्ष्यते। अतः तत्र तु आकारान्तवदपि रूपाणि भविष्यन्ति। बहुधी वा, बहुधीवे, बहुधीवाः, लता शब्दवत् रूपाणि भविष्यन्ति पक्षे। अग्रे अस्माभिः साधयिष्यन्ते सीमा, सीमे, सीमानो, दामा, दामे, दामानो। तत्र विकल्पेन डाप् भविष्यति। अतः डापः पक्षे तत्र प्रकारान्तरेणापि रूपाणि अस्माभिः तत्र श्रोतुं लप्स्यन्ते। डापि सति आकारान्तवत् रूपाणि भविष्यन्ति इति भावः। तच्च अग्रे अनुपदमेव वक्ष्यन्ते। सम्यक्। एवं ततः तद्मया उक्तमेव, डापः पक्षे रमाशब्दवत् रूपाणि भविष्यन्ति। बहुधीवा, बहुधीवे, बहुधीवाः इति भवतु। अतः तां व्यवस्थां ज्ञातुं डावुभाभ्याम् अन्यतरस्यामिति सूत्रं यावत् प्रतीक्षणीयम्। अतः ततः पूर्वम् अन्याः याः व्यवस्थाः उक्ताः ताः व्यवस्थाः सुष्ठुतया अस्माभिः अवधारणीयाः, पठनीयाः। अस्तु, अग्रे किमुच्यते इति चेत् व्याख्यात्र उच्यमानमस्ति डपावितौ। तत्रैव समन्वयनं कुर्वन् अस्ति एषः। कथं रूपत्रयमत्र लप्स्यते इति अग्रे कथयन् अस्ति। अस्तु, तत् पश्यामः। मया तु चिन्तितं अत्र त्यक्त्वा डाबुभाभ्याम् अन्यतरस्याम् इत्यत्रैव चर्चा करिष्यते, परन्तु व्याख्याता अत्र इतोपि चर्चां कुर्वन् अस्ति। अस्तु, पश्यामः। डाव् वक्ष्यते इत्यत्र कथयति डपावितौ, नाम डापि डकारस्य पकारस्य च इतसंज्ञा भवति, आ इत्येव अवशिष्यते। का स्थितिः जायते? बहुधीवन् आ इति स्थिते। टेः इति टिलोपे बहुधीव आ, बहुधीवा इति शब्दः खलु लभ्यते। बहुधीवा शब्दात् सोर्हल्ङ्यादिलोपे बहुधीवा इति रमावद्रूपं। सम्यक्, रमाशब्दवत् रूपाणि भवन्ति इति। सम्यक्। ततः ङीब्रत्वयोः डापश्चाभावे, नाम यत्र ङीब्रत्वौ भवतः, ङीब्रत्वे भवतः डापपि न भवति, सौ नाम सुप्रत्ययपरतः बहुधीवा इत्येव रूपं। सम्यक्। ङीब्रत्वयोस्तु बहुधीवरी नाम बहुव्रीहिः खलु अत्र वर्तते। अतः बहुव्रीहौ वा इत्यनेन ङीव्रत्वयोः अपि विकल्पः वर्तते। तर्हि यस्मिन् पक्षे ङीव्रत्वौ न भवतः तस्मिन् पक्षे तु नकारान्तत्वमेव तस्य शब्दस्य तिष्ठति। अतः नकारान्तत्वपक्षे राजन् शब्दवत् रूपाणि बहुधीवा, बहुधीवानो, बहुधीवानः। सम्यक्। एवं खलु। ङीव्रत्वयोः तु नाम ङीव्रत्वे यस्मिन् पक्षे क्रियेते तत्र तु बहुधीवरी नदीवत् रूपाणि बहुधीवरी, बहुधीवर्यौ, बहुधीवर्यः इत्येवं रीत्या रूपाणि अत्र भवन्ति। अतः त्रिविधानि रूपाणि अत्र भविष्यन्ति। कथयति औजसादिषु तु बहुधीवर्यौ, बहुधीवे, बहुधीवानौ इत्यादिरूपत्रयम् इति भावः। सम्यक्। तच्च डाबुभाभ्याम् अन्यतरस्याम् इत्यत्र इतोपि विस्तरेण अस्माभिः पठिष्यते। यत्र विकल्पेन डापः विधानम्
अपि पठिष्यते। ततः बहुव्रीहौ वा इति विकल्पद्वारा अपि अस्माभिः तत्र कदाचित् अस्य वार्तिकस्यापि तत्र स्मरणं क्रियेत, परन्तु अत्र तु त्रैरूप्यं लब्धम् एव अस्ति। बहुधीवरी इति ईकारान्तत्वेन, बहुधीवा बहुधीवानो बहुधीवानः इति नकारान्तत्वेन, ङीव्रत्वपक्षे च बहु नत्वरत्वपक्षे च बहु नत्वरत्वपक्षे क्षन्तव्यः, ङीव्रत्वपक्षे बहुधीवरी बहुधीवर्यो बहुधीवर्यः इति खलु। डापः पक्षे बहुधीवा बहुधीवे बहुधीवाः, ङीव्रत्वयोः डापः च अभावपक्षे बहुधीवा बहुधीवानो बहुधीवानः, एवं रूपाणि। सम्यक्, अस्तु इति एतावान् विशेषः कश्चन अत्र अस्माभिः पठितः। अधुना अग्रे वयं पठामः। अग्रे तत्र सूत्रम् आरभ्यते। पादोऽन्यतरस्याम् इत्यस्ति। अत्र पादः इति पाद् इति शब्दस्य पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। अन्यतरस्याम् इति सप्तमी विभक्तिप्रतिरूपकम् अव्ययं, विभाषार्थपरं विकल्पार्थकम् अव्ययम् इति भावः। सम्यक्, तत्र उच्यते, नाम अत्र किं किम् अनुवर्तते इत्यपि द्रष्टव्यं। नृन्नेभ्यो ङीपित्यतः ङीपित्यनुवर्तते। स्त्रियाम् इति अधिकारस्तु अस्ति एव, ज्ञाप्रातिपदिकात् इत्यस्मात् प्रातिपदिकात्यपि अनुवर्तते। ज्ञाप्रातिपदिकात् इत्यपि अनुवर्तते, सर्वमपि अनुवर्तते। अस्तु, किमुच्यते? व्याख्याता किं कथयति? कृतसमासान्त इति मूले पश्यन्तु। पाच्छब्दः कृतसमासान्तः तदन्तात् प्रातिपदिकात् ङीप्वा स्यात्। कथयति व्याख्याता? अन्तलोपात्मके समासान्ते कृते परिशिष्टः पादशब्दः इह गृह्यते इत्यर्थः। पाच्छब्दः कृतसमासान्तः, समासान्तः कः अस्ति? अत्र लोपः अस्ति वा न वा? समासान्तः प्रकृते लोपः वर्तते। संख्यासु पूर्वस्य इति पठिष्यते, अग्रे पठिष्यते समासान्ते। पञ्चमाध्यायस्य चतुर्थपादस्य 40+100तमं सूत्रं भवति, अग्रे पठिष्यते। तेन अत्र तदेव, नाम पाद इति अकारान्तः यः शब्दः वर्तते तस्य अन्ते लोप इत्याख्यः समासान्तः अथवा इत्याख्यं समासान्तं कार्यं क्रियते इति भावः। अतः अयमर्थः आयाति। कः? पाच्छब्दः कृतसमासान्तः, समासान्तः नाम लोपः। तत्र समासान्ताः प्रत्ययाः अपि भवन्ति, समासान्तः लोपोऽपि भवति। सम्यक्, तदन्तात् प्रातिपदिकात् ङीप्वा स्यात्। तदन्तात् प्रातिपदिकात् ङीप् इति प्रत्ययः विकल्पेन भवति इति भावः। सम्यक्, अग्रे कथयति। द्विपदी द्विपाद् इति रूपद्वयं साध्यते। व्याख्यातादौ कथयन्नस्ति तदन्तादिति पाच्छब्दान्तादित्यर्थः। कृतसमासान्तः यः पाच्छब्दः, नाम अकारस्य लोपः यस्य पाद इति शब्दस्य जातः वर्तते, पाद् इति अवशिष्टं वर्तते, तादृशः पाद् इति शब्दः यस्य अन्ते वर्तते तदन्तात् प्रातिपदिकात् ङी प्रत्ययः विकल्पेन भवति इति भावः। एवं खलु? कथयति? पाद् इति पञ्चम्यन्तेन प्रातिपदिकादित्यधिकृतस्य विशेषणादिति भावः। नाम एवं तदन्तविधिना अयं अर्थो लभ्यते इति भावः खलु? नाम पादन्तात् प्रातिपदिकात् ङी विकल्पेन भवति इति भावः। ऋन्नेभ्यो ङीपित्यतः ङी अनुवर्तते इत्युक्तमेव। किञ्च अष्टमम् इदं सूत्रं वयं पठन्तः स्मः इत्यपि वयं जानीमः। सम्यक्,
इतः पूर्वं मनोरच इति सप्तमं सूत्रम् अस्माभिः पठितं प्रकरणस्यास्य। अग्रे कथयति द्विपदीति एवं खलु। द्वौ पादौ यस्याः इति बहुव्रीहिः एवं खलु। अलौकिकविग्रहः कथं द्वि औ पाद औ सम्यक्। तत्र अनेकमन्यपदार्थ इत्यनेन समासः प्रातिपदिकसंज्ञा सुलुक् द्विपाद इति लभ्यते। ततः कथयति संख्यासु पूर्वस्य इति पादशब्दान्तस्य अकारस्य लोपः इति इत्यस्ति। अतः द्विपाद इति लभ्यते। ततः ङीप् एवं खलु। ततः भत्वात् नाम भत्वं लभ्यते ङीपि सति। अतः पादः पत् इति पदादेशः नाम पाद इति शब्दस्य स्थाने पदादेशः भवति एवं खलु। अतः द्वि पद ई सम्यक् इति स्थितौ मेलयामः द्विपदी इति रूपं तत्र सिद्धं भवति एवं किल। सूत्रं च इदं किं पादः पद इति अस्माभिः पूर्वं पठितम् इति स्मरामि। आम् तत्र हलन्ताधिकारे पाच्छब्दान्तं यदङ्गं भं तदवयवस्य पाच्छब्दस्य पदादेशः सुपदः सुपदा सुपद्भ्याम् इत्यादीनि रूपाणि पठितानि खलु। तत्र इदं सूत्रं पठितम्। अस्तु तर्हि द्विपदी इति रूपं सिद्धम्। तदेव कथयन् अस्ति ङीपि भत्वात् पादः पति द्विपदी इति रूपं ङीबभावे तु द्विपाद इति। आम् यतोहि विकल्पेन खलु अयं ङीप्। अतः ङीप् यदि नास्ति तर्हि भत्वमपि नास्ति, भत्वं नास्ति यदि तर्हि पदादेशोऽपि नास्ति, अतः द्विपाद इति रूपं सिद्धं भवति। सम्यक्। ततः अग्रे अग्रिमं सूत्रं भवति टाबृचि इति। गतसूत्रस्य विशेषः सम्पन्नः। टाबृचि सूत्रे द्वे पदे स्तः। टापु इति एकं प्रथमान्तं पदं भवति, ऋचि इति च अपरं सप्तम्यन्तं पदं भवति। ऋच इत्यस्य सप्तमी विभक्तेः एकवचने रुचि इति भवति। सम्यक्। स्त्रियाम् इति अधिकारः अस्ति प्रातिपदिकात् इत्यतः प्रातिपदिकात् इति लभ्यते एव। पादोऽन्यतरस्याम् इत्यस्मात् सूत्रात् पादः इत्यनुवर्तते कथयिष्यति व्याख्यातापि। व्याख्याता कथयति पादन्तात् इति मूले उक्तं खलु। सूत्रार्थं पश्यामः मूले ऋचिवाच्यायाम् एवं खलु। ऋग्वेदस्य भागविशेषः अथवा मन्त्रविशेषः ऋक् इति खलु उच्यते। तत्र मूलशब्दः ऋच्। अतः ऋचिवाच्यायां पादन्तात् टाप् स्यात् वनवः इत्यस्ति। अतः द्विपदा ऋक् इति साध्यते। व्याख्याता कथयति पादोऽन्यतरस्याम् इत्यतः अनुवृत्तेन पाच्छब्देन प्रातिपदिकात् इत्यधिकृत्य विशेषणात् इति भावः। अतः अयमर्थः लभ्यते इति भावः। कः ऋचिवाच्यायां ऋग्वेदमन्त्रविशेषे वाच्ये सः यदि विवक्षितः भवति तदा पादन्तात् टाप् स्यात् टाप् प्रत्ययः भवति इति भावः। सम्यक्। पादोऽन्यतरस्यामिति ङीपोपवादोऽयं ङीपः अयम् अपवादः भवति इति। द्विपदा ऋगिति मूले उदाहृतं खलु। द्विपदा ऋक् कथयति द्वौ पादौ यस्याः इति विग्रहः बहुव्रीहिः भवति। द्विपाद इत्यवस्थायां तद् टाप् भवति, भत्वात् पाद इत्यस्य स्थाने पदादेशः भवति। द्विपद आ द्विपदा सुप्रत्ययः भवति, हल्ङ्यादिना तस्य लोपः भवति। द्विपदा इति रूपं च सिद्धं भवति। सम्यक्। एकपदा इत्यपि अस्ति खलु। तत्र कथयति एकः पादः यस्याः। केचन ऋग्वेदमन्त्राः तादृशाः भवन्ति यत्र पादद्वयमेव अस्ति।
क्वचित् एकः अपि पादः दृश्यते, तदेव कथयति एकः पादः यस्याः इति विग्रहः। खलु उभयत्रापि टापि नाम द्विपदा द्विपद इत्यत्रापि एकपद इत्यत्रापि द्विपाद इत्यत्रापि एकपाद इत्यत्रापि टापि पादः पत् नाम पाद इत्यस्य स्थाने पदादेशो भवति इति भावः। सम्यक्। अतः एकपद एकपदा द्विपदा एकपदा इति रूपं सिद्धं भवति। सम्यक् इत्यस्ति विशेषः। अग्रे कथयति न्याप्रातिपदिकात् इति सूत्रभाष्ये तु पादशब्दसमानार्थकं पदशब्दम् अवष्टभ्य प्रत्याख्यातमेतत् इति। नाम पादशब्दसमानार्थकः अन्यः अपि एकः पदशब्दः वर्तते, तद् अवष्टभ्य नाम तद् प्रारभ्य इत्यर्थः। नाम तं विचारम् आरभ्य प्रत्याख्यातमेतत् नाम इदं सूत्रं प्रत्याख्यातमिति चिन्तयामि इति भावः। कथयति न च ऋचिवाच्यायां द्विपादि इति द्विपदी द्विपाद इति प्रयोगव्यावृत्तये एतत् सूत्रं वाच्यम्। एतद् भाष्यप्रामाण्येन तथाविधप्रयोगस्य अपीष्टत्वादित्यलम् इति। नाम भाष्यप्रमाणेन एव तथाविधप्रयोगाणां सिद्धिः अथवा इष्टत्वं लभ्यते। अतः अस्य सूत्रस्य अपेक्षा नास्ति। इदं सूत्रं प्रत्याख्यातं भाष्ये वर्तते, भाष्ये अनपेक्षा उक्ता वर्तते, सः भाष्यस्य विषयः। परन्तु सूत्रकारमतं तु अस्माभिः ज्ञातव्यमेव भवति। अतः दीक्षितेन इदं सूत्रम् अत्र पठितम्। इदमेव न, सर्वमपि प्रत्याख्यातं सूत्रं दीक्षितेन पठितमेव वर्तते। मम कौमुदी समग्रा सम्पन्ना भवतु, अत्र किमपि त्यक्तं न भवतु इति कृत्वा। सम्यक् एवं ततः अग्रे उच्यते, अग्रे भिन्नं सूत्रं वर्तते। परन्तु एकः विषयः मम बुद्धौ आगतः। पूर्वमुक्तं खलु पाच्छब्दः कृतसमासान्तः तदन्तात् प्रातिपदिकात् ङीत्वा स्यात् इति। तत्र आमां सङ्ख्यासु पूर्वस्य इत्यनेन खलु लोपः कृतः। सत्यं सत्यं सत्यं, समासान्तलोपः। अतः अत्रापि क्व द्विपदा ऋक् एकपदा ऋक् इत्यत्रापि द्वौ पादौ यस्याः एकः पादः यस्याः इति विग्रहं खलु कुर्मः। अतः द्विपाद इत्यवस्थायां सङ्ख्यासु पूर्वस्य इत्यनेन आदौ पाद इत्यत्र दकारोत्तरवर्तिनः अकारस्य लोपः वक्तव्यः। सम्यक्। तदनन्तरमेव तत्र इदं नाम टाप् प्रत्ययस्य विधानं वक्तव्यम् इति भावः। अस्तु, भाष्यस्य यः विचारः अत्र उपस्थापितः तस्य इतोपि विस्तरेण ज्ञानार्थं तु भाष्यमेव उद्घाट्य द्रष्टव्यं भवतु। नाम अग्रे गच्छामः। न षट्स्वस्रादिभ्यः इति पूर्वं सूत्रं पठितं वर्तते। तदेव कथयति इदमजन्ताधिकारे ऋकारान्तनिरूपणे व्याख्यातं नीपः टापः च निषेधविधायकम् इदं सूत्रं पूर्वमस्माभिः पठितं वर्तते, व्याख्यातं वर्तते। एवं वा न वा? तथापि अत्र प्रसङ्गानुरोधेन प्रकरणानुरोधेन वा अत्र व्याख्यायते। पञ्चेति तत्र तु तदेव ऋन्नेभ्यो ङीप् इत्यस्य निषेधः स्वस्रादिभ्यः परतः नाम अयं न प्रवर्तेत, ङीप् न प्रवर्तेत, तदर्थं तत्र निषेधः उक्तः वा न वा? परन्तु तत्र उदाहरणानि तु नोक्तानि खलु। उदाहरणानि तु अत्रैव प्रकरणे उच्यमानानि सन्ति। अतः
उदाहरणानि इदानीम् उच्यन्ते। पञ्च इति, पञ्चन इति शब्दः खलु भवति। जस् इति प्रत्ययः भवति, तस्य यद्यपि जश्शसोः लुक् इत्यनेन लुकं कुर्मः, षड्भ्यो लुक् इत्यनेन लुकं कुर्मः, तदेव कथयति खलु इह अन्तरङ्गत्वात् नान्तलक्षणीपि प्राप्ते। वा न वा, नान्तलक्षणीं प्राप्तः खलु भवति, केन? ऋन्नेभ्यो ङीप् इत्यनेन। षट्त्वान् निषेद्धे, षट्संज्ञापि भवति, षणान्ता षट्, एवं खलु। तत्र षट्संज्ञा अस्ति, अतः कृत्वा न षट्स्वस्रादिभ्यः इति निषेधः प्रवर्तते इति भावः। षड्भ्यो लुक् इति जश्शसोः लुकि नलोप इति भावः। जश्शसोः लुक् भवति, अतः नकारस्य लोपो भवति। पञ्च इत्येव स्त्रियामपि रूपं भवति इति भावः। सम्यक्। अग्रे एवमेव स्वस्रादिगणे अन्येपि ये शब्दाः पठिताः वर्तन्ते, तेषां विषये अपि इत्थमेव अत्र ज्ञेयम्। चतस्रः तत्रापि कथयति। चतस्रभावे सति ऋदन्तलक्षणङीप् न स्वस्रादित्वात् चतस्रशब्दोऽपि, तिसृशब्दः चतस्रशब्दः खलु। चतस्र इति शब्दोऽपि तत्र स्वस्रादिगणे पठ्यते खलु, अतः प्रकृते अपि ङीप् न भवति, ऋदन्तलक्षणः ङीप् न प्रवर्तते इति भावः। एवं खलु इत्यस्ति विषयः। तत्र स्त्रियां तिसृ चतस्रु इति खलु आदेशः विधीयते, तदा ऋदन्तलक्षणः ङीपत्र प्राप्तः भवति। यद्यपि मूलतः तु शब्दः कः? स्त्रियां त्रिचतुरोः तिसृ चतस्रु इति खलु कथयामः। मूलतः तु शब्दः चतुर् इति भवति। त्रि इति इकारान्तः, चतुर् इति रेफान्तः। एवमेव तिसृशब्दविषये अपि ज्ञेयम् इति चिन्तयामि अहं, परन्तु तस्य उदाहरणं तु मूले नैव दृश्यते। यदि तस्य स्थाने अपि तिसृ इति आदेशः भवति खलु, अतः अस्तु कथयति न षट्स्वस्रादिभ्यः इति ङेवेव अस्तु अस्तु, ततः पूर्वं किम् उक्तवान्? ङीप् न स्वस्रादित्वात्, नाम ङीप् न भवति, अतः चतस्र अस् यणं भवति, चतस्र अस् चतस्रस् सस्य रूपे विसर्गे सति चतस्रः इति रूपं सिद्धं भवति। एवं खलु। ततः ननु न षट्स्वस्रादिभ्यः इति ङीवेव प्रतिषिध्यताम्। वा न वा? किं तावनुवृत्त्या नान्तत्वात् टापः प्रसक्तेः अभावेन तन्निषेधवैयर्थ्यत्वात्। वा न वा? तत्र सूत्रार्थः न षट्स्वस्रादिभ्यः इत्यस्य सूत्रार्थः अस्माभिः तत्र पठितः खलु। षट्स्वस्रादिभ्यः परतः ङीप् टापौ न स्तः, नाम यथा यथं ङीप् प्राप्तः चेत् सः ङीप् न भवति, टाप् प्राप्तश्चेत् सोऽपि न भवति। तत्र पूर्वपक्षः एषः उपस्थापितः। कः? नाम ङीपः एव निषेधः उच्यते। तत्र अजाद्यतष्टाप् इत्यतः टापः अपि अनुवृत्तिं विधाय टापः अपि निषेधः यः उच्यते, तेन किं? कुतः इति चेत् नान्तत्वात् टापः प्रसक्तेरभावेन, नाम नान्तत्वम् अस्ति चेत् टापः सूत्रान् न प्रवर्तते। टापे तु अदन्तत्वम् अजादिगणपठितत्वं वा अपेक्षितं भवति। वा न वा? एवं खलु। टापः प्रसक्तेरभावेन तन्निषेधवैयर्थ्यत्वात्, नाम तस्य निषेधः तर्हि व्यर्थः खलु। प्राप्तिरेव नास्ति तर्हि निषेधोऽपि कुतः उच्यते? टापः प्राप्तिरेव नास्ति तर्हि तस्य निषेधोऽपि कुतः उच्यते? एवं खलु इत्यतः आह। अतः कथयति किं? पञ्चेत्यत्रेति मूले पश्यन्तु। पञ्च इत्यत्र न लोपे कृते अपि, नाम नकारस्य लोपः क्रियते। केन? न लोपः प्रातिपदिकान्तस्य। षणान्ता षट् इति षट्संज्ञां प्रति
मूले आदौ समग्रां पङ्क्तिमेव पठामः। षणान्ताषडिति षट्संज्ञां प्रति न लोपस्वपस्वरसंज्ञातुकविधिषु किं कथयति? न लोपस्वरप्रसक्तिरेव नेति क्षन्तव्यः। मूले एव द्रष्टव्यं। न लोपस्वर इति न लोपस्य असिद्धत्वात्। न लोपः तत्र असिद्धः, न लोपः न जातः वर्तते। न षट्सुस्रादिभ्यः इति न टाप्। एवं खलु? पश्यन्तु, तत्र विचारः अस्ति। व्याख्याता कथयति पञ्च इत्यत्र न षट्सहस्रादिभ्यः इति न टाप् इत्यन्वयः। नाम समग्रायाः पङ्क्तेः, मूले या पङ्क्तिः अधुनैव पठिता, तस्याः पङ्क्तेः अन्वयं कथयति वा न वा? कथयति अदन्तलक्षणष्टाब् इति शेषः, नाम अदन्तलक्षणष्टाब् अत्र प्राप्तः भवति। एवं खलु? अग्रे कथयति नान्तलक्षणीपि प्रतिषिद्धे सति वा न वा? जश्शसोः लुकि वा न वा? नान्तलक्षणङीपस्य तु ङीपः तु निषेधः उच्यते। केन? न षट्सहस्रादिभ्यः इत्यनेन। तथा जश्शसोः लुक् भवति, ततः न लोपः भवति। न लोपे कृते अदन्तत्वात्, तदनन्तरम् अदन्तत्वं लभ्यते खलु, पञ्च इति। प्राप्तस्य टापः, अदन्तत्वात् टाप् खलु प्राप्तः भवति। टापः प्रतिषेधार्थम् इह टाबनुवृत्तिरिति टाबनुवृत्तिरावश्यकी इति यावत्, नाम टापः अनुवृत्तिः अत्र अपेक्षिता भवति इति भावः। मानव अग्रे पुनः अत्र पूर्वपक्षः। न च नलोपस्य असिद्धत्वात् टापः प्रसक्तिरेव नेति वाच्यं वा न वा? नाम नलोपः असिद्धः कुतः? नलोपस्सुप्सर्वसंज्ञातु विधिषु। अतः टापः प्रसक्तिरेव न भवति। भोः, अत्र नलोपः असिद्धः वर्तते इति कृत्वा, अतः टापः प्रसक्तिरेव नास्ति। तर्हि तन्निवृत्त्यर्थं टापः अनुवृत्तिरपि न षट्सहस्रादिभ्यः इत्यत्र कुतः विधेया इति न वक्तव्यं। कुतः कथयति सुप्सर्वसंज्ञातुग्विधिषु टाप् विधेः अनन्तरभावेन। नाम सुप्सर्वसंज्ञातुग्विधिषु इत्यत्र टाप् विधिः नान्तर्भवति। तस्मिन् कर्तव्ये नलोपस्य असिद्धत्वाभावात्। नाम टाप् विधौ कर्तव्ये नलोपस्य असिद्धत्वं न भवति, नलोपः सिद्धः एव भवति इति भावः। अतः अदन्तत्वं लभ्यते, अतः टाप् प्राप्तः भवति। अतः तस्य निवृत्त्यर्थं निषेधः वक्तव्यः। निषेधः यदि वक्तव्यः तर्हि टापः अनुवृत्तिः अत्र आनेय क्व न षट्सहस्रादिभ्यः इत्यत्र। अग्रे उच्यते पुनः पूर्वपक्षः। ननु न षट्सहस्रादिभ्यः इत्यत्र सत्यामपि टावनुवृत्तौ कथमिह षट्संज्ञा निबन्धनस्तन्निषेधः वा न वा? नाम षट्सहस्रादिभ्यः इत्यत्र सत्यामपि टावनुवृत्तौ षट्संज्ञानिबन्धनः तन्निषेधः कुतः, कथं? कथयति नलोपे कृते षट्संज्ञा विरहात्। नाम नलोपे कृते तु षट्संज्ञा एव न भवति खलु वा न वा? कथयति न च टाप् निषेधे कर्तव्ये नलोपस्य असिद्धत्वं शङ्क्यं। नाम टाप् निषेधे कृते नलोपस्य असिद्धत्वं न वक्तव्यं। कुतः? टाप् निषेधस्य सुप्सर्वसंज्ञातुविधिषु अनन्तर्भावादित्यतः वा न वा? नलोपे कृते अपि असिद्धत्वात् इत्यन्तं मूले पश्यन्तु। नलोपे कृते अपि षणान्ताषटिति षट्संज्ञां प्रति नलोपस्सुप्सर्वसंज्ञातुविधिषु इति नलोपस्य असिद्धत्वात् न षट्सहस्रादिभ्यः इति न टाप्, नाम इत्यनेन टाप् न भवति इति भावः वा न वा? नाम नलोपस्य असिद्धत्वं वर्तते कस्य दृष्टौ? षणान्ताषटिति षट्संज्ञायाः दृष्टौ इति भावः वा न वा? परन्तु तदेव अत्र उक्तं खलु। ननु पुनः सः पूर्वपक्षः पठनीयः। ननु न षट्सहस्रादिभ्यः इत्यत्र सत्यामपि टावनुवृत्तौ कथम् इह षट्संज्ञानिबन्धनस्तन्निषेधः? यतोहि नलोपे कृते षट्संज्ञा विरहात्, नलोपे कृते षट्संज्ञा एव न भवति। ततः उक्तं न च टावनिषेधे कर्तव्ये नलोपस्य असिद्धत्वं शङ्क्यम्। टावनिषेधस्य सुप्सर्वसंज्ञातुविधिषु
अनन्तरभावात् नाम टावन्निषेधः यः वर्तते सः सुप्संज्ञातु विधिषु इत्यत्र नान्तर्भवति भोः। टाव् विधिः भिन्नः, टाव् निषेधः भिन्नः। एतद् विधिद्वयमपि सुस्वरसंज्ञातु विधिषु नान्तर्भवति। सुप्संज्ञातु विधिषु कृते इति च सूत्रम् अस्माभिः विस्तरेण पूर्वं पठितमस्ति शब्दाधिकारे, एवं खलु। इत्यतः आह न लोपे कृते अपि इत्यादि असिद्धत्वादित्यन्तम् अग्रे कथयति। टाव् निषेधविधिः अयं षट्संज्ञामपि विधत्ते, एवं खलु। कार्यकालपक्षाश्रयणात् इति कश्चन विचारः। टाव् विधिः, टाव् निषेधविधिः यः वर्तते कः? न षट्स्वस्रादिभ्यः इति यः निषेधः वर्तते सोऽयं विधिः षट्संज्ञामपि विधत्ते, नाम षट्संज्ञायाः विधानमपि करोति कार्यकालपक्षाश्रयणात्, एवं खलु। कार्यकालं संज्ञापरिभाषं यथोद्देशं संज्ञापरिभाषम् इति पूर्वं पठितं खलु। अतः अत्र कार्यकालपक्षम् आदाय षट्संज्ञा अपि वर्तते। न लोपे सत्यपि षट्संज्ञा वर्तते इति भावः। कथयति ततश्च तस्मिन् कर्तव्ये, टाप् निषेधे कर्तव्ये न लोपस्य असिद्धत्वेन, न लोपस्य असिद्धत्वं भवति षट्संज्ञायाः निर्बाधतया, नाम षट्संज्ञा अत्र निर्बाधः भवति इति कृत्वा षट्संज्ञानिबन्धनष्टाप् प्रतिषेधोऽत्र निर्बाधः इति भावः। अतः षट्संज्ञानिबन्धनः यः टाप् वर्तते सः अत्र तस्य निषेधः अत्र निर्बाधः, नाम सः निषेधः अत्र प्रवर्तते एव, टापः प्रतिषेधः अत्र प्रवर्तते एव। अग्रे कथयति वस्तुतस्तु न लोपस्य असिद्धत्वे अपि भूतपूर्वषट्संज्ञाम् आश्रित्य टाव् निषेधः उपपद्यते इति प्रकारान्तरेण उपायान्तरम् उक्तं वर्तते। भूतपूर्वषट्संज्ञाम् आश्रित्य अत्र टाव् निषेधः उच्यते। अत एव षट्संज्ञायां न लोपस्य असिद्धत्वस्य न फलम् इति न लोपः सुप्सुरसंज्ञातु विधिषु इति सूत्रे भाष्ये उक्तमित्याहुः इति कथयन्ति इति भावः। सम्यक्। अत्र व्याख्यायां सर्वविधदृष्ट्या अपि विचारः कृतः वर्तते, परन्तु मूले विषयः निर्भ्रान्तः वर्तते। निर्भ्रान्तः तु व्याख्यागतोपि वर्तते एव, मूले सामान्यतया उक्तं। पश्यन्तु, पञ्च इत्यत्र न लोपे कृते अपि षणान्ता षट् इति षट्संज्ञां प्रति न लोपः सुप्सुरसंज्ञातु विधिषु कृते न लोपस्य असिद्धत्वात्, न लोपस्य असिद्धत्वं भवति वा न वा। न षट्सहस्रादिभ्यः इति न टाप् न षट्सहस्रादिभ्यः इत्यनेन टाप् न भवति, नाम तत्र न लोपः न जातः वर्तते इति भावः। अतः प्रकृते न षट्सहस्रादिभ्यः इत्यनेन टापः निषेधः उच्यते इति भावः इति अर्थः प्रवर्तते वा न वा। तदेव वस्तुतः अत्र मूले यदि चिन्तनं कुर्मः तर्हि तु टापः अनुवृत्तेः अपेक्षा नास्ति इति वदेव खलु भाति। पुनः अवलोक्यतां, पञ्च इत्यत्र न लोपे कृते अपि, नाम न लोपस्य नकारस्य लोपः कृतः, सम्यक्। षणान्ता षट् इति षट्संज्ञां प्रति, षणान्ता षट् क्व भवति? प्रथमाध्यायस्य प्रथमे पादे भवति, एवं खलु। न लोपस्य सुप्सुरसंज्ञातु विधिषु कृति इति न लोपस्य असिद्धत्वात्, नाम नकारस्य लोपस्य असिद्धत्वं भवति, नाम नकारः न लुप्तः, तत्र नकारः अस्ति एव, एवं खलु। नाम षणान्ता षट् इति षट्संज्ञां प्रति न लोपः असिद्धः वर्तते, सम्यक्। नाम न लोपे कृते अपि तत्र षणान्ता षट् इत्यनेन या षट्संज्ञा वर्तते, एवं खलु। परन्तु नकारलोपे सति षट्संज्ञा कथं तिष्ठेत् वा न वा। तदर्थं तत्र उक्तं खलु व्याख्याने भूतपूर्वगतिम् आश्रित्य इति खलु। अतः तदेव कथयन् अस्ति, न लोपे कृते अपि षणान्ता षट् इति षट्संज्ञां प्रति, नाम न लोपः कृतः चेदपि षणान्ता षट् इति
षट्संज्ञां प्रति न लोपः असिद्धः इत्युच्यते खलु। तथा चेत् कथयति इति न लोपस्य असिद्धत्वात् न षट्सहस्रादिभ्यः इति न टाप्, नाम न षट्सहस्रादिभ्यः इत्यनेन अत्र टाप् न भवति। नाम अत्र न षट्सहस्रादिभ्यः इत्यस्य निषेधार्थं नकारलोपः, नाम टापः प्राप्त्यर्थं प्रकृते, टापः निषेधार्थं प्रकृते अदन्तत्वमपि लभ्यमानं वर्तते। न लोपस्य असिद्धत्वार्थम् अत्र षट्संज्ञा अपि आश्रीयमाणा वर्तते इति कार्यद्वयमपि अत्र चर्चितम् इव दृश्यते। अत्र इतोपि एकवारं चर्चां वयं श्वः करिष्यामः। श्वः चर्चां विधाय पुनः अग्रे गमिष्यामः। अद्यतनपाठः तावत् अत्र उपसंह्रियते। तावत् अत्र भवन्तः अपि चिन्तनं कृत्वा अग्रिमपाठाय सज्जाः भवन्तु। अस्तु। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च स्त्रीप्रत्ययप्रकरणस्य षष्ठः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।